केदारनाथ कवचम केयूरादिविभूषितैः करतलैरत्नाङ्कितैः सुन्दरं नानाहारविचित्रपन्नगयुते हैमाम्बरैर्मण्डितं हस्ताभ्यां धृतखड्गपात्रडमरुशूलं सदा बिभ्रतम् वाजीवाहनदैत्यदर्पदलनं केदारमीशं भजे। ॐ केदारः पूर्वतः पातु चाग्नेयां रवलेश्वरः दक्षिणे वारिजाक्षस्तु नैऋत्यां रक्षसूदनः पश्चिमे पन्नगेशश्च वायव्यां दैत्यनाशकः उत्तरे उत्तरेशश्च ईशान्याम् ईश एव च ऊर्ध्वं गङ्गाधरः पातु धरायां च त्रिविक्रमः एवं दशदिशोऽन्यस्य पश्चादङ्गेषु विन्यसेत् शिखायां रेणुकानाथो मस्तके बाललोचनः बालं मे रक्ष भगवन् भूमध्ये मेदिनीपतिः नेत्रयोज्योतिर्नाथश्च कर्णयोः कीर्तिवर्धनः कुण्डलीनाः कपोलौ च नासिकां विघ्ननाशनः औष्ठद्वयमुमानाथो दन्तयोर्धरणीधरः जिह्नायां वेदजिह्नश्च हनुश्च हनुमप्रियः ग्रीवायां नीलकण्ठश्च स्कन्दौ स्कन्दप्रियङ्करः बाहोः शस्त्रं भृतां श्रेष्ठो हस्ते डमरुद्धारकः हृदयं विश्वनाथश्च उदरं मे जनप्रियः नाभिं पातु गुहावासः कटिमध्ये कृपालभृत् गृहे गृहनिवासश्च उरुम्ब्यामुक्षवाहनः जान्वोर्जन्नुसुताधारी जङ्गयोजङ्गनोद्वली गुल्फयोर्गूढकर्तात्मा पादयोः पदन्वितः नखेषु रोमकूपेषु व्यापकः सर्वसन्धिषु अग्रहः पातु मे खड्गी पृष्ठतः पातु शूलवान् पातु मां पात्रधारी च वातपित्तकफादिषु जले जलधरः पातु स्थले स्थाणुः सनातनः महार्णवे महादुर्गे अग्निचोरभयेषु च शस्त्रच्युतेषु यो रक्षेत् रत्नासुरनिबर्हणः सुप्तिप्रमादविपदैरक्ष मां गिरिवासकः य इदं कवचं दिव्यं केदारस्य महात्मनः पठन्ति शृण्वते वाणी सर्वपापैः प्रमुच्यते।